इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः दिव्यानन्द झा आदौ मुख्य वार्ताः एकस्मिन् एव वर्षे देशे कोविड ऊनविंशति संक्रमण प्रतिरोधी सूच्यौषधस्य निर्माणाय भारतीय वैज्ञानिकानां भूमिका प्रधानमन्त्रिणा नरेन्द्र मोदिना प्रशंसिता। देशे अधुनावधि द्वाविंशति कोटि एकचत्वारिंशल्लक्षं च जनाः कोविड प्रतिरोधी सूच्यौषधं प्राप्तवन्तः। कोविड ऊनविंशति संक्रमण प्रकरणेषु शनैः शनैः अपचितिः स्वस्थतामितो च वृद्धिः भवति। सम्प्रति स्वस्थतामितिः वर्धित्वा प्रतिशतं 93.1 मिता जातास्ति। केन्द्र प्रशासनद्वारा गतदिने अशेषे अपि देशे एम्फोटेरिसिन बी इति औषधस्य 121,000 च कूप्यः आवंटिताः, अपि च रिजर्व बैंकस्य द्वैमासिक मौद्रिक नीतौ मुख्य कुसीद मितिषु न किञ्चित् अपि परिवर्तनम्। प्रियाः श्रोतारः, कोरोना महामारीं विरुध्य देशः एकता भावनया युध्यते। भवन्तः अपि यथायोग्यं सूच्यौषधं स्वीकृत्य अस्माभिः सह सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखावरकं धारयन्तु, सामाजिक दूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। औषधम् अपि अवधानता अपि। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अवदत् यत् भारतं सर्वस्मिन् अपि क्षेत्रे आत्मनिर्भरं भवितुं कृतसंकल्पम् अस्ति। असौ अवदत् यद्यपि कोविड ऊनविंशति महामारी कारणात् एतल्लक्ष्य प्राप्तये गतिः मन्दा अभवत्, परन्तु विभिन्न क्षेत्रेषु आत्मनिर्भरं दृढं च भवितुम् अस्माकं कश्चन संकल्पः अस्ति। CSIR इति वैज्ञानिक औद्योगिक अनुसन्धान परिषदः दृश्य श्रव्य संवाद तन्त्रीयस्य एकस्य उपवेशनस्य अध्यक्षतां कुर्वन् श्रीमोदी उक्तवान् यत् देशः कृषि अन्तरिक्ष विज्ञान आपत् प्रबन्धन रक्षा प्रविधि सूच्यौषधादिषु क्षेत्रेषु आत्मनिर्भरः भवितुं कृतसंकल्पः अस्ति। तेन उक्तं यत् वैज्ञानिकाः कोविड परीक्षणोपकरण प्राणवायु औषधानाम् उत्पादने देशम् आत्मनिर्भरं कृतवन्तः। प्रधानमन्त्री अवदत् यत् वैज्ञानिकानां प्रयासैः एव देशः कोविड ऊनविंशति महामार्याः समाह्वानं सफलतापूर्वकं सम्मुखीकरोति। एकस्मिन् एव वर्षे देशे कोविड ऊनविंशति संक्रमण प्रतिरोधी सूच्यौषधस्य निर्माणाय प्रधानमन्त्रिणा भारतीय वैज्ञानिकानां भूमिका प्रशंसिता। तेन उक्तं यत् यया गत्या यावता परिमाणेन च एतत् कार्यं सम्पादितं तत् निश्चयेन ऐतिहासिकम् अभूतपूर्वं च अस्ति। श्रीमोदी उक्तवान् यत् ऋतुदशा परिवर्तन सदृशानि समाह्वानानि सम्मुखीकर्तुं वैज्ञानिकाः सज्जाः भवेयुः। अत्र अवसरे केन्द्रीय विज्ञान प्राविधिक मन्त्री डॉ हर्षवर्धनः, वित्तमन्त्री निर्मला सीतारमणः, रेल विभागीयः मन्त्री पीयूष गोयलः, अनेके वैज्ञानिकाः, वरिष्ठाः अधिकारिणः च उपस्थिताः आसन्। गतदिने प्रशासनेन उक्तं यत् देशे अधुनावधि 22,41,00,000 च जनाः कोविड प्रतिरोधि सूच्यौषधं प्राप्तवन्तः। नवदिल्ल्यां गतदिने स्वास्थ्य मन्त्रालयस्य संयुक्त सचिवः लव अग्रवालः एतद्विषये सविस्तरं विज्ञापितवान्। श्री अग्रवालः अवदत् यत् देशे कोविड ऊनविंशति संक्रमण प्रकरणेषु तज्जन्य मृत्युमितौ च शनैः शनैः अपचितिः स्वस्थतामितौ च वृद्धिः भवति। केन्द्रीय रसायन उर्वरक मन्त्री सदानन्द गौड़ा उक्तवान् यत् गतदिने अशेषे अपि देशे एम्फोटेरिसिन बी इति औषधस्य 121,000 च कूप्याः आवंटिताः। श्री गौड़ा उक्तवान् यत् केवलं कर्णाटकाय एव 9,750 च कूप्यः आवंटिताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य विश्व पर्यावरण दिवसस्य समारोहावसरे दृश्य श्रव्य संवाद तन्त्र माध्यमेन सहभागितां करिष्यति। विश्व पर्यावरण दिवसार्थम् एतद्वर्षीयं शीर्षकम् अस्ति भद्रतर पर्यावरणाय जैवोन्धन प्रोत्साहनम्। रिजर्व बैंकस्य द्वैमासिक मौद्रिक नीतौ मुख्य कुसीद मितिषु न किञ्चित् अपि परिवर्तनं जातम्। रिजर्व बैंकस्य प्रमुखेन शक्तिकान्त दासेन एतद्विषये सूचितम्।